नह्य सन्नस्त संकल्पः नह्य सन्नस्त संकल्पः योगी भवति भ भा, महाप्राणा योगी भवति कश्चन कश नॉट कस कश्चन योगी भवति कश्चन यं सन्न्यासमितिप्राहुः यं सन्न्यास मितिप्राहुः योगम् तम् पाण्डव योगम् तम् विद्धि पाण्डव नह्यसन्यस्त सङ्कल्पः सन्न्यस्त सङ्कल्पः योगी भवति कश्चन योगी भवति कश्चन यम् प्राहुः यं सन्न्यासमितिप्राहुः यं सन्न्यासमितिप्राहुः योगं तं विद्धिपाण्डव योगं तं पाण्डव योगं तं विद्धि पाण्डव यं सन्न्यासमितिप्राहुः योगं तं विद्धि पाण्डव यं सन्न्यासमितिप्राहुः योगं तं विद्धि पाण्डव यं सन्न्यासमितिप्राहुः

योगी भवति कश्चन योगी भवति कश्चन न ह्यसन्यस्तसङ्कल्पः योगी भवति कश्चन न ह्यसन्यस्तसङ्कल्पः योगी भवति कश्चन न ह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन यं प्राहुः योगं तं विद्धि पाण्डव न ह्यसन्यस्तसङ्कल्पः योगी भवति कश्चन यं प्राहुः योगं तम् विद्धि पाण्डव न ह्यसन्यस्तसङ्कल्पः योगी भवति कश्चन यं प्राहुः योगं तं विद्धि पाण्डव न ह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन Pandava, O Arjuna, Yam, that which is Sanyasam iti. As Sanyasa, Prahuhu is defined Tam Yogam Vidhi. Understand that that same thing is Yoga. He, because Asanyasta Sankalpaha, the one who does not give up intentions to perform actions, kashchana such a person Yogi Nadhavati can never become a yogi. Arjuna, Yoga and Sannyasa are one and the same. One does not become a yogi without giving up desire and aversion. One becomes a yogi only by giving up desire for actions and by freeing the mind from its disturbances. Pandava, Arjuna. దేనినైతే సన్యాసం సన్యాసం ఇది అని అంటారో అని నిర్వచిస్తారో తం యోగం విద్ధి అదే యోగం కూడా అని తెలుసుకో హి ఎందుకంటే ఏ విధంగా అంటే అసన్యస్త సంకల్ప సంకల్పాలను విడిచిపెట్టని వాడు కష్టన ఎవ్వడూ కూడా యోగి నభవతి యోగి కాలేడు అర్జున సన్యాసము యోగము రెండు ఒకటే అని తెలుసుకో సంకల్ప వికల్పాలను విడిచిపెట్టనివాడు యోగి కాలేడు यं सन्न्यासमितिप्राहुहो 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 यो गम् बिद्धि पाण्डव योगम तम् बिद्धि पाण्डव योगम तम् बिद्धिपाण्डव योगम तम् बिद्धिपाण्डव योगम तम् बिद्धिपाण्डव यो गम तम् बिद्धिपाण्डव योगम तम् बिद्धिपाण्डव यो गम तम् बिद्धिपाण्डव यो गम तम् बिद्धि पाण्डव यो गम तम् बिद्धि पाण्डव यम् सन्न्यासमिति प्राहुः योगम् तम् विद्धि पाण्डव यं संन्यासमिति प्राहु यो गम तम् बिद्धि पाण्डव यं संन्यासमिति प्राहुः यो गम तम् बिद्धि पाण्डव यं सन्न्यासमिति प्राहुः यो गम तम् पाण्डव यं संन्यासमिति प्राहुः यो गम तम् पाण्डव यं सन्न्यासमितिप्राहु यो गम तम् बिद्धि पाण्डवा यं सन्न्यासमिति प्राहुः यो गम तम् बिद्धि पाण्डव यं सन्न्यासमिति प्राहुः यो गम तम् बिद्धि पाण्डव यं सन्न्यासमिति प्राहुः यो गम तम् पाण्डव यं संन्यासमिति प्राहुः यो गम तम् बिद्धि पाण्डव नह्यसन्न्यस्तसङ्कल्पः नह्यसन्न्यस्तसङ्कल्पः ह्यसन्न्यस्तसङ्कल्पः नह्यसन्न्यस्तसङ्कल्पः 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 नह्यसञस्त सङ्कल्पः न हि अस अन्यस्त संकल्पः योगी भवति कश्चन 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 न ह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन नह्यसन्न्यस्तसङ्कल्पः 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 योगी भवति कश्चन नह्यसंन्यस्तसङ्कल्पः योगी भवति कश्चन नह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन नह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन नह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन यम् सन्न्यासमिति प्राहुः योगम् तम् विद्धि पाण्डव नह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन यम् सन्न्यासमिति प्राहुः योगम् तम् विद्धि पाण्डव नह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन यं सन्न्यासमिति प्राहुः योगम् तम् बिद्धिपाण्डव नह्य सन्न्यस्तसङ्कल्पः योगी भवति कश्चन यम् सन्न्यासमिति प्राहुः योगम् तम् बिद्धिपाण्डव नह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन यं संन्यासमिति प्राहुः योगम् तम् बिद्धिपाण्डव नह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन यम् सन्न्यासमितिप्राहुः योगम् तम् बिद्धिपाण्डव नह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन यं संन्यासमिति प्राहुः योगं तम् बिद्धिपाण्डव नह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन यं सन्न्यासमिति प्राहुः योगं तम् बिद्धिपाण्डव नह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन यं सन्न्यासमिति प्राहुः यो गं तम् बिद्धिपाण्डव नह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन यम् सन्न्यासमिति प्राहुः योगम् तम् बिद्धि पाण्डव नह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन